भगवते रुद्राय ओम नमः शिवाय नमस्ते रुद्रमण्यवभूतो दैशवे नमः नमस्ते सुदन्वने बाहुभ्यां मददे नमः यात ईशुष्वतमा शिवं बभूवदे नमः शिवा सरव्यायादवतयानो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तयान सर्वासन्दमया गिरिशन्दाहितागतिः यामिशङ्गिरिशन्दहस्ते विभर्ष्यस्तवे शिवाङ्गिरित्रदा कुरु माहि गुंसि पुरुषं दिगदो शिवेन वचसाद्भागिरिसाच्चावधामसि यथा न सर्वमित्यगतैष्मगुं सुमनासतो अतिह बोधति वक्ता प्रथमो दैव्योऽभिषतो अहेकुश्च सर्ववान् भयन् सर्वा आश्च यातु धान्यः असह्यस्ताम्रोर्णवदवभ्युश्च मङ्गलः ये चेमागुं रुद्राभितो दिक्षुषिता सहस्रशो वैशाखं हेडैमहे अदयो सर्वनीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयाजनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे अदो येऽस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्चतन्मनस्तोभयोरात्म्योज्यां याश्च देहस्तैषवः पराता भगवो वपा अपदच्च धनुस्वगं सहस्राजहते सुधे निशिरिहल्यान मुखाशिवो न सुमना भव विज्जन्तुनकवर्दिनो विशल्यो बाणवाकुमुथा अनेशन्नस्येषवाभुरश्रीसङ्गतिः या देहे तुर्मे विष्णुहस्ते बभूवते नमः तया अस्मान् विश्वतस्त्वमैक्ष्मया परिपूजा नमस्ते अस्वायुधाय नातताय विष्णवे भाभ्यामुदते नमो बाहुभ्यां तव तन्मने परितेरन्वनो हेतिरस्मानुनक्तु विश्वतः अधो यज्ञस्तवारे स्मन्देहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्नि कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाधिपतये नमो नमो ऋषेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सुन्दराय ऋषीमदेवतीनां पतये नमो नमो बभ्रुषाय विव्याधिनीनां पतये नमो नमो हरिकेशाय